ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चार श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीः स्तनुते न्यायबोधिनीम्। एतावत्पर्यन्तं परामर्शजन्यं ज्ञानम् अनुमितिः, अनन्तरं व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः। यथा वह्निव्याप्य धूमवानयं पर्वतः इति ज्ञानं परामर्शः इत्युक्तम्। तत्र व्याप्तिविषयकत्वम् एवं पक्षधर्मता विषयकत्वम् इति इदं द्वयमपि यदि विषकलिततया निवेश्यते तस्य अर्थः कः इत्युक्तौ व्याप्तिनिष्ठ प्रकारतायां पक्षधर्मतानिष्ठ विषयता निरूपितत्वं यदि न निवेश्यते तर्हि किं भवति इत्युक्तौ व्याप्ति विषयकत्वं पृथक्तया एवं पक्षधर्मता विषयकत्वं पृथक्तया यदि ज्ञाने निवेश्यते तदा धूमः वह्निव्याप्यः आलोकवांश्च पर्वतः इति समूहालम्बनात्मकं यद् ज्ञानमस्ति तदपि व्याप्ति विषयकं पक्षधर्मता विषयकं च भवति इत्यतः तस्यापि ज्ञानस्य परामर्शत्वापत्तिः। किन्तु तस्य ज्ञानस्य परामर्शत्वं नेष्यते। यत्र धूमे वह्निव्याप्तिः गृहीता तस्मिन्नेव धूमे यदि पर्वतरूप पक्षधर्मता ज्ञायते तदानीमेव तेन ज्ञानेन पर्वतो वह्निमान् इत्यनुमितिर्जायते। तदेव अत्र किं व्याप्ति प्रकारका भिन्नं यत् पक्षसंबंध विषयक ज्ञानं तत्परामर्शः इति लभ्यते इत्युक्तम्। इति एतादृशः अर्थः भवति। यद् एतादृशार्थः भवति तर्हि एवं सति धूमो वह्निव्याप्यः आलोकवांश्च पर्वतः आलोकवान् पर्वतः इत्याकारक समूहालम्बनेपि उक्त परामर्श लक्षणम् अस्ति इति अतिव्याप्तिः। किं व्याप्ति विषयकत्वं पक्षधर्मता विषयकत्वम् इति इदद्वयमपि अत्र अस्ति। किमर्थं धूमः वह्निव्याप्यः इत्यत्र व्याप्यः नाम व्याप्ति विशिष्टः, अतः व्याप्तिः तत्र विषयः। एवं आलोकवान् पर्वतः इत्यनेन कः अर्थः लभ्यते? पर्वते आलोकः इत्यर्थः भवति। इत्यतः पक्षः भवति पर्वतः। पक्षधर्मता नाम किमित्युक्तं? पक्षवृत्तित्वम्। अतः पक्षवृत्तित्वम् अत्र विषयः भवति इत्यतः तत्र किम् आलोकवान् पर्वतः इत्याकारक समूहालम्बन ज्ञाने व्याप्ति विषयकत्वम् एवं पक्षधर्मता विषयकत्वं चास्ति इति अतिव्याप्तिः। अतिव्याप्तिरित्यस्य कोऽर्थः? तस्य परामर्शत्वं नेष्यते किन्तु तस्य परामर्शत्वापत्तिः इति। तद्वारणाय किं निवेश्यते? पक्षनिष्ठ विशेष्यता निरूपित हेतुनिष्ठ प्रकारता निरूपित व्याप्तिनिष्ठ प्रकारताशालि ज्ञानम् इति निवेश्यते। तर्हि एतदेव परामर्शः नाम स्मृतिभिन्नं वा? स्मृतिः नास्ति, स्मृतिर्नास्ति। स्मृत्याकारकं भवतु मानसप्रत्यक्षम् इति वक्तुं स्मृतिः इति किमर्थं नोच्यते? अनन्तरं व्याप्तिज्ञानं स्मृत्वा व्याप्तिं स्मरति। नो पर्वतो वह्निमान् इति पर्वतो धूमवान् इति पर्वते धूमज्ञानेन व्याप्तिस्मरणं भवति, तदस्ति स्मृत्यात्मकम्। तेन इदं ज्ञानं जायते इति भवति। स्मृतिरित्येव स्वीकर्तुमपि शक्यते। यतः अनुभवः नाम प्रकृते अनुभवेषु क्वापि अत्र अन्तर्भावः नैव वक्तुं शक्यते खलु। अतः ज्ञातानामेव पदार्थानाम् अत्र विषयत्वम् अस्ति इत्यतः अत्र स्मृतित्वं वक्तुं शक्यते, क्लेशः नास्ति। तथा च अतः किं कृतमत्र? पक्षनिष्ठ विशेष्यता निरूपिता या हेतुनिष्ठा प्रकारता तादृश प्रकारता निरूपिता या व्याप्तिनिष्ठा प्रकारता तादृश प्रकारता निरूपकं ज्ञानं। किमपि नास्ति।
पक्षनिष्ठ नाम हेतुनिष्ठ प्रकारतायाम् अथवा व्याप्तिनिष्ठ प्रकारतायां तथा मास्तु। हेतौ व्याप्तिरस्ति वा उत किं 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 हेतौ व्याप्तिरस्ति वा? एवं हेतौ एव व्याप्तिर्भवति। आम्। हा एकं निमिषम् अत्रैव एकं चित्रस्य निर्माणं कुर्मः एकस्य तेन किञ्चित् एकं निमिषम् इदानीं दृश्यते खलु? इदानीं न दृश्यते। न दृश्यते वा? आम् दृश्यते दृश्यते। इदानीं पश्यन्तु अयं भवति पक्षः। पक्षः हेतुः व्याप्तिः। ज्ञातं खलु? इदानीं व्याप्तिः कुत्र अस्ति इत्युक्तौ हेतौ अस्ति। व्याप्तिः कुत्र अस्ति? हेतौ अस्ति। एवञ्च व्याप्तिः हेतौ हेतुः कुत्र अस्ति? कुत्र अस्ति इत्यस्य मम कः आशयः इत्युक्तौ कुत्र विशेषणम् इति एवमस्ति। अथवा उभयथापि वक्तुं शक्यते। तथा च एवं रीत्या अत्र विषयाः सन्ति। तथा च पक्षः किं भवति? विशेष्यं भवति। व्याप्तिः प्रकारं भवति, प्रकारः भवति। हेतुः विशेष्यमपि भवति, प्रकारोऽपि भवति। अतः अत्र हि प्रकारता विशेषता उभयमपि विद्यते, किन्तु व्याप्तौ प्रकारता मात्रं विद्यते, पक्षे विशेष्यता मात्रं विद्यते। अवगतः वा अयं विषयः? साध्यः नाम व्याप्तिर्वा? किं साध्यः नाम? साध्यम् अत्र वस्तुगत्या एतावत्पर्यन्तं नागतं। साध्यं वस्तुगत्या इतोपि किञ्चित् उपरि गन्तव्यम्। अत्र भवति साध्यम्। तत्र वह्निः साध्यं वह्निः। इदानीं साध्यनिरूपिता व्याप्तिर्भवति। व्याप्तिः कुत्र विद्यते? व्याप्तिः धूमे विद्यते। एवञ्च धूमे व्याप्तिर्विद्यते। धूमश्च कुत्र विद्यते? पक्षे पर्वते विद्यते। अतः इदानीं यदि पश्यामश्चेत् किं भवति इत्युक्तौ इदानीं चेत् कथं भवति? व्याप्तः अपि इदानीं प्रकारता विशेषता इति सर्वम् आगच्छति। इदानीं मया तु साध्यप्रभृतिपक्षपर्यन्तम् उक्तं, किन्तु पक्षप्रभृतिसाध्यपर्यन्तमपि गन्तुं शक्यते। ग्रन्थे कथमस्ति इत्युक्तौ पश्यन्तु। इदानीं पक्षनिष्ठविशेष्यतानिरूपित, अत्र साध्यपर्यन्तं न गतं। पक्षनिष्ठविशेष्यतानिरूपित हेतुनिष्ठप्रकारतानिरूपित व्याप्तिनिष्ठप्रकारता निरूपकं ज्ञानम् इति उक्तम्।
तथा च अस्माभिः एवं रीत्या अपि गन्तुं शक्यते, अतः इतः वा गन्तुं शक्यते। कथञ्चिदपि अत्र ज्ञानपर्यन्तं सम्बन्धः परिकल्पयितुं शक्यः। इदानीम् इदं ज्ञानं कीदृशम् इत्युक्तौ इदमेव प्रकृते अस्माकं परामर्शः नाम। अर्थनिरूपकं ज्ञानं वा व्याप्तिनिष्ठनिरूपकं किं ज्ञाने? किमपि नास्ति। इदानीं परामर्शः नाम किमित्युक्तं? ज्ञानं, परामर्शः ज्ञानम्, एते सर्वेपि तत्र विषयाः। इदं कीदृशं ज्ञानमस्ति? परामर्शः तस्य आकारः कः, कथमस्ति आकारः? वह्निव्याप्य धूमवान् अयं पर्वतः। वह्निव्याप्य धूमवान् पर्वतः इति खलु अस्ति। एवञ्च इदानीम् अत्र पश्यन्तु, इदानीं वह्निः व्याप्य धूमवान् पर्वतः कथमस्ति? साध्यं नाम किं? वह्निः व्याप्तिः। वह्निः व्याप्यः नाम साध्यनिरूपिता व्याप्तिः। व्याप्यः नाम व्याप्तिवैशिष्ट्यमुक्तं कुत्र हेतौ, अतः हेतुर्भवति व्याप्यः। अतः व्याप्तिः हेतौ विशेषणं। हेतु धूमवान्, धूमः हेतुः, अतः धूमवान् भवति पर्वतः पक्षः। अतः अत्र कथमस्ति? साध्यं प्रकारः, व्याप्तिः प्रकारः, हेतुः प्रकारः, पक्षः विशेष्यम् इत्यपि वक्तुं शक्यते। तथा सति कथं भवति? साध्यनिष्ठप्रकारता निरूपित, व्याप्तिनिष्ठप्रकारता निरूपित, हेतुनिष्ठप्रकारता निरूपित, पक्षनिष्ठविशेष्यता निरूपकं ज्ञानम् इत्यपि वक्तुं शक्यते। विपरीतमपि वक्तुं शक्यते। पक्षनिष्ठविशेष्यता निरूपित, हेतुनिष्ठप्रकारता निरूपित, व्याप्तिनिष्ठप्रकारता निरूपित, साध्यनिष्ठप्रकारता निरूपकं ज्ञानम् इत्यपि वक्तुं शक्यते। अस्य इदानीम् अस्माभिः किञ्चित् किं कुर्मः? अस्य एव उदाहरणतया पूर्वमपि कदाचित् उक्तं, तथापि पुनः उच्यते। ह्यः इदमेव उक्तं मया। मुकुटं राजा रथः भूतलं। तर्हि अत्र कीदृशं ज्ञानं भवति इत्युक्तौ मुकुटवद् राजवद् रथवद् भूतलम्। मुकुटवद् राजवद् रथवद् भूतलम् इति अत्र भवति। तर्हि अत्र किं? मुकुटः, मुकुटं राज्ञिप्रकारः, राजा रथे, रथः भूतले। तर्हि अत्र कथमस्ति? मुकुटनिष्ठप्रकारता निरूपित, राजनिष्ठप्रकारता निरूपित, रथनिष्ठप्रकारता निरूपित, भूतलनिष्ठविशेष्यता निरूपकं ज्ञानम् इदं भवति। विपरीतमपि सम्भवति। इदानीम् अयम् अंशः अवगतो वा? आम्। तर्हि इदानीम् अत्र गच्छामः, उपरि गच्छामः। इदानीम् एवं रीत्या यदि निवेश्यते, अत्र किं कृतं? सर्वेषां बन्धनं कृतं, बन्धनमिव कृतम्। अतः इदमेव ज्ञानम् एतादृशं भवति। पूर्वं कथमासीत् इत्युक्तौ व्याप्तेः साक्षात् तदपि कथं भवति इत्यपि दर्शयिष्यामि। पूर्वं कथमासीत् इत्युक्तौ एवमासीत्। पूर्वं कथमासीत्? व्याप्तिनिष्ठप्रकारता निरूपकत्वं निरूपकम्, अथ च हेतु पक्षनिष्ठ हेतुवत् पक्षनिष्ठ विशेषता निरूपकञ्च ज्ञानम् इत्येव आसीत्।
तर्हि तर्हि एतादृशश्चेत् परामर्शः तर्हि पूर्वं यत् यः समूहालम्बनात्मकः परामर्शः स्वीकृतः सोऽपि तादृशः भवति। धूमः वह्निव्याप्यः आलोकवांश्च पर्वतः। धूमः वह्निव्याप्यः आलोकवान् पर्वतः इत्यस्मिन्नपि ज्ञाने पश्यन्तु कथमस्ति। धूमः वह्निव्याप्यः इत्युक्तौ व्याप्तिः विषयः भवति। साध्यं वह्निव्याप्यः नाम व्याप्तिर्विषयः, अतः व्याप्तिनिष्ठविषयता निरूपकत्वम् अस्ति। आलोकवान् पर्वतः, आलोकः हेतुः कश्चित् कुत्रचित् आलोकः हेतुर्भवति। तर्हि आलोकवान् पर्वतः इत्यस्मिन् इत्यत्र कुत्र गतमिदम् आलोक आलोकवान् पर्वतः इत्यत्र हेतुर्भवति किं आलोकः। अतः आलोकवान् पर्वतः इत्यत्र आलोकनिष्ठप्रकारता निरूपित पक्षनिष्ठविशेष्यता निरूपकत्वम् इतीदमप्यस्ति। इत्यतः धूमः वह्निव्याप्यः आलोकवांश्च पर्वतः इत्यपि ज्ञानं तादृशं भवति। अतः किं कृतम्, एवं रूपेण तस्य बन्धनं कृतं यत् व्याप्तिः कुत्र विशेषणतया नाम कुत्र प्रकारतया भासते कीदृशं च तादृशं ज्ञानं भवति इत्युक्तौ हेतौ एव, नाम यः हेतुः पक्षे विषय प्रकारतया भासते तस्मिन्नेव हेतौ यदि व्याप्तिः प्रकारतया भासते तादृशमेव ज्ञानं प्रकृते स्वीकर्तव्यम् इत्यर्थः प्रकृते लभ्यते। तेन पूर्वोक्तं यत् ज्ञानम् आसीत् तस्य ग्रहणं नैव सम्भवति इति उच्यते। अवगतं वा? वह्निव्याप्यः धूमे वर्तते, वह्निव्याप्यः आलोके कथं? वह्निव्याप्य आलोके अस्ति इति मया नोक्तम्। व्याप्यः नाम व्याप्तिभीष्टः। धूमः वह्निव्याप्यः, धूमे एव वह्निव्याप्तिरस्ति। एवं रीत्या भवति। अतः तद्वारणाय पक्षनिष्ठविशेष्यता निरूपित हेतुनिष्ठप्रकारता निरूपित व्याप्तिनिष्ठप्रकारताशालिज्ञानं परामर्शः इति निष्कर्षः कर्तव्यः। एतादृशपरामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। एतादृशपरामर्शजन्यं यज्ञानं तद्भवति अनुमितिः। पर्वतो वह्निमान् इत्यनुमितिः इति तज्जन्यं पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः इति। सिमरन् अवगतं वा? कृत्स्नं तु नावगतम्। अवगतम्। उच्चैः किमपि नैव ज्ञायते। कृत्स्नं नावगतम्, ईषदवगतम्। अन्येषां? शिवाली? किञ्चित् न अवगतम्। प्राक्तनपाठाः पूर्वत् एकवारं श्रोतव्याः सर्वैः अपि। किं भवतां नाम कक्षायां ये सन्ति प्रथमवर्षे तेषां कृते उच्यते। एतादृशपरामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। अनुमितिपरामर्शयोः विशिष्य कार्यकारणभावश्च इत्थं भवतु। तर्हि इदानीं परामर्शः नाम ज्ञानमस्ति। परामर्शः इदं कीदृशं? वह्निव्याप्य धूमवानयं पर्वतः इति ज्ञानं परामर्शः। तर्हि इदानीं तत्र पुनः वह्निनिष्ठप्रकारता निरूपित व्याप्तिनिष्ठप्रकारता निरूपित धूमनिष्ठप्रकारता निरूपित पक्षनिष्ठविशेष्यता निरूपकत्वम् इति अस्ति। तत्रापि पुनः किञ्चिदितः किं धर्माणामपि अवच्छेद्यावच्छेदकभावं घटयित्वा उच्यते। अनन्तरं किम् अनुमितेः अपि पुनः तत्र कथमस्ति इत्युक्तौ द्वेधा तत्र भवति। अनुमितौ तु उद्देश्यं विधेयः इत्यपि भवति, प्रकारः विशेष्यः इत्यपि भवति। उद्देश्य विधेय भावः अन्यः, प्रकार विशेष्य भावः अन्यः।
यथा इदानीं पर्वतः वह्निमान् इति मया उच्यते अथवा पर्वते वह्निः इति उच्यते। अत्र पर्वतस्य उद्देश्यत्वम् उभयत्रापि पर्वतो वह्निमान् इत्यत्र वा भवतु पर्वते वह्निः इत्यत्र वा भवतु उभयत्रापि पर्वत एव उद्देश्यः वह्निरेव विधेयः। किन्तु पर्वतो वह्निमान् इत्यत्र पर्वतः भवति विशेष्यं वह्निः भवति प्रकारः। पर्वते वह्निः इत्यत्र पर्वते इति षष्ठ्यन्तं भवति प्रकारः वह्निर्भवति विशेष्यः इति तत्र भाव किं तत्र विशिष्य तत्र भेदस्तु भवति। कुत्र प्रकार विशेष्य भावस्थले तु भेदः भवति। अत्र पश्यन्तु कथमुच्यते बह्नित्वावच्छिन्न संयोग संबंधावच्छिन्न विधेयता निरूपित पर्वतत्वावच्छिन्नोद्देश्यताशाल्यनुमितित्वावच्छिन्नं प्रति किमपि नास्ति। पर्वतः वह्निमान् इत्यनुमितिं प्रति इत्यस्य एवं रूपेण अर्थवर्णनं शास्त्रपरिभाषया भवति। पर्वतः वह्निमान् इत्यत्र पर्वतः उद्देश्यम् अतः पर्वते उद्देश्यता। तर्हि पूर्वं यद् उक्तं तत् स्मर्तव्यं। पर्वतः उद्देश्यं चेत् उद्देश्यता पर्वतनिष्ठा उद्देश्यतावच्छेदकं पर्वतत्वं पर्वतत्वावच्छिन्ना उद्देश्यता। एवमेव वह्निर्विधेयश्चेत् विधेयता वह्निनिष्ठा विधेयतावच्छेदकं वह्नित्वं वह्नित्वावच्छिन्ना विधेयता। एवमेव केन संबंधेन पर्वते वह्निः साध्यते इत्युक्तौ संयोगसंबन्धेन इत्युच्यते। अतः संयोगसंबन्धः अपि कीदृशः भवति इत्युक्तौ विधेयतावच्छेदकः। नाम वह्नित्वावच्छिन्न विधेयता सा एव पुनः संयोगसंबन्धावच्छिन्ना अपि भवति। इदं विषयकलिततया। इदानीं विधेयतायाः उद्देश्यतायाश्च निरूप्य निरूपकभावः भवति। यथा प्रकारता निरूपिता विशेष्यता भवति तद्वद् विधेयता निरूपिता उद्देश्यता इत्यपि भवति। इदानीं सर्वं मिलित्वा उच्यते चेत् कथं भवति? वह्नित्वावच्छिन्न संयोगसंबन्धावच्छिन्न विधेयता निरूपित पर्वतत्वावच्छिन्न विशेष्यता निरूपिका अनुमितिः इत्युक्तौ पर्वतो वह्निमान् इत्यनुमितिर्भवति। तादृश अनुमितित्वावच्छिन्नं प्रति नाम सकल अनुमितिं प्रति तादृश निखिल अनुमितिं प्रति कीदृशं ज्ञानं कारणं? वह्नित्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारता निरूपित धूमत्वावच्छिन्न प्रकारता निरूपित पर्वतत्वावच्छिन्न विशेष्यताशालि निर्णयः कारणम्। वह्नित्वावच्छिन्न किमपि नास्ति तदेव स्मर्तव्यम्। अत्र किं इदमुक्तं खलु? एकं निमिषम्। साध्यं वह्निः खलु, अतः वह्नित्वं तत्र अस्ति। एवं तत्रैव प्रकारता अपि अस्ति। वह्नित्वावच्छिन्न प्रकारता निरूपिता या किं वह्नित्वावच्छिन्न प्रकारता निरूपिता व्याप्तित्वावच्छिन्न प्रकारता। यतः व्याप्तिः प्रकारः अतः व्याप्तौ प्रकारता। हेतुः नाम धूमः प्रकारः अतः धूमे प्रकारता। अतः धूमत्वावच्छिन्नत्वं प्रकारतायां व्याप्तित्वावच्छिन्नत्वं प्रकारतायां वह्नित्वावच्छिन्नत्वं प्रकारतायां पक्षः विशेष्यम् अतः पक्षे विशेष्यता अतः विशेष्यतायां पर्वतत्वावच्छिन्नत्वं। तर्हि एतेषां पुनः निरूप्य निरूपकभावः यदि घटयित्वा उच्यते तदा कथं भवति? वह्नित्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारता निरूपित धूमत्वावच्छिन्न प्रकारता निरूपित पर्वतत्वावच्छिन्न विशेष्यता निरूपकं ज्ञानं कीदृशं तत्? वह्निव्याप्य धूमवान् पर्वतः इत्याकारकं ज्ञानं भवति। इदं प्रायः एकदा एव प्रथमवारं यदा उच्यते तदा नैव अवगम्यते। तदा अवगतमिव अपि कदाचित् भवेत्, प्रायः नैव अवगम्यते। सत्यं खलु? प्रायः नैव अवगम्यते खलु? किञ्चित् तत्र उद्देश्यः उद्देश्य विधेयः एवं प्रकारता विशेष्यता अयं स्थले
उद्देश्य विधेय भावः अयं स्थले प्रकारता विशेष्य भावः इति निर्दिष्टं वा इति भवता इदानीं यदुक्तं तत्र प्रथमं पर्वतो वह्निः पर्वते वह्निः एवं तत्र किमपि नास्ति उद्देश्य विधेय भावस्थले इदमेव ज्ञातव्यं यत् ज्ञातं तदु सः भवति उद्देश्यं स उद्देश्यः अथवा यत् नैव ज्ञायते स एव अज्ञायमानस्यैव विधेयत्वं ज्ञातस्य उद्देश्यत्वं प्रकारविशेषभावस्थले तथा नियमः नास्ति यत्किञ्चित् प्रकारः यत्किञ्चित् विशेषं भवितुम् अर्हति अयं भेदः अतः इदानीम् अहम् एकम् अभ्यासमेव दास्यामि यथा वह्निव्याप्य धूमवानयं पर्वतः इत्यत्र इदानीं यथा वा वह्नित्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारता निरूपित धूमत्वावच्छिन्न प्रकारता निरूपित पक्षत्वावच्छिन्न पर्वतत्वावच्छिन्न विशेष्यता निरूपक ज्ञानम् इत्युक्तं तत्र व्याप्त्यंशम् अघटयित्वा नाम व्याप्तिः इति विषयः तथैव भवतु धूमः वह्निः पर्वतः इत्यस्ति खलु तस्य स्थाने अन्ये ये केचन पदार्थाः भवन्तु क्रमस्तु एवमेव भवेत् प्रथमः वह्निः अनन्तरं व्याप्तिः अनन्तरं धूमः अनन्तरं पर्वतः व्याप्तेः तावत् तस्य परिवर्तनं मास्तु अन्येषां परिवर्तनं भवतु यत्किञ्चित् तद् साधु वा भवेत् असाधु वा भवेत् वस्तुगत्या व्याप्तिर्भवेत् न वा किन्तु अभ्यासार्थं तु एवं रीत्या किञ्चित् 5 अथवा 10 उदाहरणानि विलिख्य गणे स्थापयन्तु अयम् अभ्यासः यदि इदम् अवगम्यते तर्हि अग्रे इतोपि किञ्चित् क्लेशम् अस्य उपरि किञ्चित् इतोपि किञ्चित् योजयित्वा उच्यते अतः इदम् अवगम्यते चेत् तस्य अवगमनम् इतोपि सुकरं भवति अतः तत् अभ्यासं कृत्वा श्वः गणे स्थापयन्तु पुनः एकवारं पाठं शृण्वन्तु